इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् भारतं प्रखर वैज्ञानिकानां नवोन्मेष वैज्ञानिकानां च साहाय्येन अन्तरिक्ष प्रौद्योगिक्याः क्षेत्रे नूतन मापदण्डान् स्थापयत्। श्री मोदी बाबा साहेब अम्बेडकरं डॉक्टर राजेन्द्र प्रसादं डॉक्टर श्यामा प्रसाद मुखर्जिनं च समेत्य संविधान सभायाः सर्वेभ्यः जनेभ्यः नमनं कृतवान्। एतेषां नेतॄणां विचारेभ्यः जनाः प्रेरणां गृह्णन्तु इति स उक्तवान्। इस्राएल फिलिस्तीन देशयोः सशस्त्र समूहस्य हमासस्य च मध्ये युद्धविराम चर्चायाः प्रथमचरणस्य आरम्भः निर्धारित समयात् त्रिहोरायाः विलम्बेन जातः। भारतीय ऋतुविज्ञान विभागेन पश्चवर्ती विक्षोभकारणात् अग्रिमेषु 5 दिवसेषु जम्मू कश्मीर, हिमाचल प्रदेश, उत्तराखण्ड चेत्येषु राज्येषु अतिवृष्टेः, हिमपातस्य च संचेतना प्रसारिता। अपि च अंडर 19 इति महिलानां 20-20 क्रिकेट क्रीडायां भारतेन अद्य मलेशिया देशस्य क्वालालम्पुरे वेस्टइण्डीज दलं 9-2 पराजितम्। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् भारतं प्रखर वैज्ञानिकानां नवोन्मेष वैज्ञानिकानां च साहाय्येन अन्तरिक्ष प्रौद्योगिक्याः क्षेत्रे नूतन मापदण्डान् स्थापयत्, येन भावि समाह्वानानां समाधानम् उपलब्धो भविष्यति। अद्य आकाशवाण्याः मन की बात कार्यक्रमस्य 18-तमे अंके सः अन्तरिक्षक्षेत्रे प्राप्तानाम् उपलब्धीनां प्रशंसाम् अकरोत्। ये सभी उपलब्धियां इस बात का प्रमाण है कि भारत के वैज्ञानिक और इनोवेटर्स भविष्य की चुनौतियों का समाधान देने के लिए कितने विजनरी हैं। हमारा देश आज स्पेस टेक्नोलॉजी में नए कीर्तिमान स्थापित कर रहा है। मैं भारत के वैज्ञानिकों, इनोवेटर्स और युवा उद्यमियों को पूरे देश की ओर से शुभकामनाएं देता हूं। श्री मोदी बेंगलुरु नगरस्य अन्तरिक्ष क्षेत्रस्य पिक्सेल इत्याख्यायाः स्टार्टअप इति संस्थायाः प्रशंसां कृतवान्। अनया देशस्य प्रथमः निजी उपग्रह पुञ्ज फायरफ्लाई इति सफलतया प्रक्षेपितम्। प्रधानमन्त्रिणा उक्तं यत् एतत् साफल्यम् आत्मनिर्भरतायाः महत्वपूर्णं सोपानम् अस्ति। प्रधानमन्त्री 75तमं गणतन्त्रदिवसमालक्ष्य देशवासिभ्यः अग्रिमशुभकामनाः प्रदत्तवान्। सः उक्तवान् यत् अस्मिन् वर्षे गणतन्त्रदिवसस्य विशेषं महत्वं वर्तते, यतोहि अस्माकं संविधानस्य कार्यान्वयनस्य 75 वर्षाणि पूरितानि सन्ति। श्री मोदी बाबा साहेब अम्बेडकरं डॉक्टर राजेन्द्र प्रसादं डॉक्टर श्यामा प्रसाद मुखर्जिनं च समेत्य संविधान सभायाः सर्वेभ्यः जनेभ्यः नमनं कृतवान्। एतेषां नेतॄणां विचारेभ्यः जनाः प्रेरणां गृह्णन्तु इति सः उक्तवान्। प्रधानमन्त्रिणा जनवरी मासस्य 25 दिनाङ्के आयोक्ष्यमाणस्य राष्ट्रिय मतदातृ दिवसस्य महत्वविषये अपि चर्चा कृता। अस्मिन्नेव दिने देशे निर्वाचनायोगस्य स्थापना जाता। श्री मोदी अवदत् यत् संविधान निर्मातृभिः संविधाने निर्वाचनायोगाय अथ च लोकतन्त्रे जनसहभागितायै च बृहत् स्थानं प्रदत्तम्। अपि च निर्वाचनायोगस्य भूमिकां योगदानं च प्रशंसनीये। उत्तरप्रदेशस्य प्रयागराजनगरे प्रवर्तितस्य कुम्भमेलकस्य विषये प्रधानमन्त्री प्रोक्तवान् यत् अयं समानतायाः, सौहार्दस्य च असाधारणः सङ्गमः अस्ति। सः अवदत् यत् कुम्भः विविधतायाम् एकतायाः उत्सवः अस्ति। अस्मिन् समये सङ्गमे विशालः जनसमूहः दृश्यते। श्रीमोदिना उक्तं यत् कुम्भकाले धनिकाः निर्धनाः च मिलित्वा सङ्गमे स्नानं कुर्वन्ति। एषः एकतायाः महाकुम्भः अस्ति। सः प्रोक्तवान् यत् यथा प्रयागराजे, उज्जैने, नासिके, हरिद्वारे च कुम्भस्य आयोजनं भवति, तथैव गोदावरी, कृष्णा, नर्मदा, कावेरी नदीनां तटे पुष्करम् इत्यस्य आयोजनं भवति। प्रधानमन्त्रिणा उक्तं यत् अयोध्यायां रामलला इत्यस्य प्राणप्रतिष्ठायाः 1 वर्षं पूर्णं जातमस्ति। तथा च पौष शुक्ल द्वादश्यां तिथौ लक्षशः रामभक्ताः रामलला इत्यस्य दर्शनं कृत्वा तस्य आशीर्वादं गृहीतवन्तः। सः अवदत् यत् विकासस्य पथे गच्छद्भिः अस्माभिः स्वस्य रिक्थस्य संरक्षणं कर्तव्यम्, तस्मात् प्रेरणाम् आदाय अग्रे गन्तव्यम्। प्रधानमन्त्री अन्यैः जीवैः सह मनुष्यस्य सम्बन्धस्य विषये अवदत् यत् भारतीय संस्कृति रिक्थः च अस्मान् परितः पशुपक्षिभिः सह प्रेम्णा जीवितुं शिक्षयतः। सः असमस्य नौगांव नगरस्य उदाहरणम् उद्धृतवान् यत् ग्राम्यजनाः गजानां भोजनार्थं नेपियर तृणं रोपितवन्तः।
श्री मोदी इत्यनेन छत्तीसगढ़े गुरु घासीदास तमोर पिंगला तथा मध्यप्रदेशे रतापानी बाग अभयारण्ययोः स्थापनामालक्ष्य प्रसन्नता प्रकटिता। स्टार्टअप इंडिया कार्यक्रमस्य नववर्षपूर्तेः अनन्तरं प्रधानमन्त्रिणा उक्तं यत् एषः कार्यक्रमः केवलं बृहन्नगरेषु एव नास्ति, तथा च अर्धाधिकाः स्टार्टअप द्वितीयस्तरस्य तृतीयस्य च नगरेभ्यः कार्यं कुर्वन्ति। स अवदत् यत् अम्बाला, हिसार, कांगड़ा, चेंगलपट्टू, विलासपुर, ग्वालियर, वासिम इत्यादिषु देशेषु क्षेत्रेषु बहवः स्टार्टअप संस्थायाः कार्यं कुर्वन्ति। तथा च गतवर्षे नागालैंड देशे क्षेत्रे स्टार्टअप पञ्जीकरणे 200-अधिकाः वृद्धिः अभवत्। सः स्वामी विवेकानन्दस्य चर्चां कृतवान्। यः अवदत् यत् यस्य मानवस्य स्वविचाराणां प्रति उत्साहः भवति सः एव स्वलक्ष्यं प्राप्तुं समर्थः भवति। श्री मोदी इत्यनेन उक्तं यत् कोऽपि विचारं सफलं कर्तुम् उत्साहः सर्वाधिकः महत्त्वपूर्णः भवति। सः अवदत् यत् समर्पणम्, उत्साहः च निश्चितरूपेण नवीनतायाः, सृजनशीलतायाः, सफलतायाः च मार्गं प्रशस्तं करोति। नेताजी सुभाषचन्द्र बोसस्य योगदानं स्मरता प्रधानमन्त्रिणा उक्तं यत् नेताजी इत्यस्य जन्मदिवसः जनवरी मासस्य 23 दिनाङ्के शौर्यदिवसत्वेन आचरिष्यते। श्री मोदी इत्यनेन उक्तं यत् एकः कुशलः प्रशासकः इति नाम्ना नेताजी अनेकानि कार्याणि अकरोत्। जनकल्याणार्थं तस्य प्रयत्नाः अद्यापि स्मर्यन्ते। श्री मोदी यूनाम् आह्वानं कृतवान् यत् ते नेताजी विषये यथाशक्ति पठन्तु, तस्य जीवनात् निरन्तरं प्रेरणां स्वीकुर्वन्तु इति। प्रधानमन्त्री अरुणाचल प्रदेशस्य दीपक नवमस्य विषये चर्चां कृतवान्, यः सेवायाः अद्वितीयम् उदाहरणं स्थापितवान्। दीपक महोदय एकं वासगृहं चालयति यत्र शारीरिक मानसिक दिव्याङ्गान् अतिरिच्य वृद्धानां मादकद्रव्यव्यसनिनः च परिचर्या क्रियते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। आन्ध्रप्रदेशे केन्द्रीय सहकारिता मन्त्री अमित शाह अद्य विजयवाड़ायां एनडीआरएफ इति राष्ट्रिय आपदमोचनबलस्य 20 स्थापनादिवससमारोहे भागम् अभजत्। अत्रावसरे गृहमन्त्रिणा कृष्णा विले इत्यस्य कोण्डापाउल्लूरु क्षेत्रे राष्ट्रिय आपदप्रबन्धन संस्थानस्य एनआईडीएम इत्यस्य दक्षिणपरिसरस्य उद्घाटनं कृतम्। तेन आवासीयमाध्यमेन विजयवाड़ायां एनडीआरएफ इत्यस्य 10 बटालियन इत्येतत् बिहारस्य सुपोल क्षेत्रे एनडीआरएफ इत्यस्य क्षेत्रीय मोचनकेन्द्रं तिरुपतौ क्षेत्रीयापराध विज्ञान प्रयोगशालाया च भवनस्यापि उद्घाटनं कृतम्। श्री शाहेन अन्तर्जालीय पटलमाध्यमेन गोरखपुरे एनडीआरएफ इत्यस्य क्षेत्रीय मोचनकेन्द्रस्य अपि शिलान्यासो विहितः। इस्राएल फिलिस्तीन देशयोः सशस्त्र समूहस्य हमासस्य च मध्ये युद्धविरामचर्चायाः प्रथमचरणस्य आरम्भः निर्धारित समयात् 3 होरायाः विलम्बेन जातः। गजा क्षेत्रस्य इतिहासे एकस्य घातक संघर्षस्य समापनदिशि एतत् एकं प्रमुखं सोपानमिति अस्ति। मध्यस्थः कतार देशः युद्धविरामस्य आरम्भस्य पुष्टिं कृत्वा अवदत् यत् अद्य मुक्ताः प्रथमेषु बन्दकेषु केचन एव विदेशीय नागरिकतां धारयन्ति इति। इस्राएल देशस्य प्रधानमन्त्रिणा सामाजिकान्तर्जालीय सन्देशे उल्लिखितं यत् तेषां बन्धकानां सूची प्राप्ता अस्ति, ये बन्धकाः अद्य मुक्ताः भवितुम् अर्हन्ति। स अवदत् सुरक्षाप्रतिष्ठानम् अधुना विवरणं परीक्षते। प्रयागराजे महाकुम्भ मेलापके सेक्टर 49 इत्यत्र अद्य अग्निकाण्डं दुर्घटितं, येन क्षेत्रात् धूमस्य विशालः समूहः दृष्टाः। अस्मिन् अग्निकाण्डे एकः जनः व्रणितः, यस्मै उपचाराय चिकित्सालयं प्रेषितं वर्तते। अग्निकाण्डस्य एकं दृश्याङ्कनं महाकुम्भ 25-2000 इत्यस्य सामाजिकान्तर्जालीय पटले प्रसारितम्। प्रशासनं तत्क्षण एव साहाय्योद्धारकार्यक्रमं सुनिश्चितं कुर्वदस्ति। अस्थायी निवासस्थले, शयनशिबिरे इत्यत्र भोजननिर्माणावधौ अग्निः प्रज्वलितः इति कथ्यते, परञ्च आधिकारिकरूपेण पुष्टिः न जाता। सम्प्रति अग्निः नियन्त्रणे अस्ति। अधुना सर्वं पूर्ववत् सामान्यमस्ति। भारतीय पुरुष महिला दले अद्य खो-खो विश्वचषक स्पर्धाया निर्णायकद्वन्द्वे नवदिल्ल्याः इन्दिरागान्धी आन्तरिकक्रीडाङ्गणे नेपालदलं सम्मुखीकरिष्यतः। भारतीय महिला दलस्य क्रीडा 6 वादने समारब्धं, तदनन्तरं पुरुषाणाम् अन्तिमक्रीडा पादोन 8 वादने भविष्यति। अंडर 19 इति महिलानां 20-20 क्रिकेट क्रीडायां भारतेन अद्य मलेशिया देशस्य क्वालालम्पुरे वेस्ट इण्डीज दलं 9 स्तोभैः पराजितम्। मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् भारतं प्रखर वैज्ञानिकानां नवोन्मेष वैज्ञानिकां च साहाय्येन अन्तरिक्ष प्रौद्योगिक्या क्षेत्रे नूतन मापदण्डान् स्थापयत्। श्री मोदी बाबा साहेब अम्बेडकरं, डॉक्टर राजेन्द्र प्रसादं, डॉक्टर श्यामा प्रसाद मुखर्जिनं च समेत्य संविधानसभायाः सर्वेभ्यः जनेभ्यः नमनं कृतवान्।
अपि च अंडर 19 इति महिलानां 20-20 क्रिकेट क्रीडायां भारतेन अद्य मलेशिया देशस्य क्वालालम्पुरे वेस्ट इंडीज दलं 9 पराजितम् इति वार्ताः।